श्री नवरत्नमाला नवरत्नमालास्तोत्रं माणिक्यं ततो रावणनीताया सीतायाक् शत्रुकर्षणः एष पदमन्वेष्टुं चारणाचरिते पथी मुत्यं यस्य त्वेतानि चत्वारि वानरेन्द्रयता तव स्मृतिर्मध्युदीर्दाक्ष्यं स न प्रवालम् अनिर्वेद श्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वा प्रवर्तकः मरकतं नमोस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्य नमोस्तु चन्द्रार्कमरुद्गणेभ्यः पुष्परागम् प्रियान्न सम्भवे दुःखम् अप्रियाद दिगं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मना क्षीरकं रामकमलपत्राक्ष सर्वसत्त्वमनोहरः रूपदक्षिण्यसम्पन्न प्रसुतो जनकात्मजे इन्द्रनीलम् जयत्यति बलो रामो लक्ष्मणच्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानाम् निहन्त मारुतात्मजः गोमेधिकम् यत् यस्ति पतिशुश्रूषा यत्यस्ति चरितं तपः यतिवात्येकपत्नी त्वं सीतो भवघनुमतः वैडूर्यं निवृत्तवनवासं तं त्वया सार्द्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रश्यसि राघवम् इति श्रीयाञ्जनेय स्तोत्रं सम्पूर्णम्